છે। આજે હું તમને સંસ્કૃત ભાષામાં આપણા સ્વતંત્રતા દિવસ વિશે કંઈક કહેવા માંગુ છું। ભારતः ब्रिटिश शासनतः पंचदश अगस्त 1997 तमे वर्षे स्वतंत्रता प्राप्तवान्। तत्र वयं सर्वे अत्र स्वातन्त्र्य दिवस्य संगच्छा अत्र उपस्थितः। स्वातन्त्र्य दिने सर्वे बलिदान कृते मनुष्यस्य याद कर शक्नोमि। भगत सिंह, सुभाष चंद्र बोस, खुदीराम बोस स कदापि अहम न भूली शक्नुं कर्तोमि। गांधी जी एकमात्र नेता अस्ति स अहिंसाया पाठ द्वारा स्वतंत्रता प्राप्तवान् कर्ति। भारतस्य ब्रिटिश शासनतः 1968 तमे वर्षे स्वातन्त्र्य प्राप्तवान् तथा च 1997 तमे वर्षे કેટલાક સ્વાતંત્ર્ય સેનાએ બલિદાન આપ્યું। આગળના બ્રિટિશ શાસન આજ્ઞાના વિરુદ્ધ પ્રથમ મંગલ પાંડે આજ્ઞાના સ્વયં પ્રાણ ત્યાગ કૃતવંત। અદ્યવય ભારત બ્રિટિશ શાસન 1997 तमे वर्षे अगस्त मासय 15 अगस्त स्वातन्त्र्यता अभवत्। अहम भारतीय अस्ति एते कारण अहम आत्माने गौरव अनुभवति। वयं सर्वे स्वातन्त्र्य दिवसे प्रतिज्ञा कर्तुं वयम् अहं देशं प्रति स्वदेश प्रति निष्ठावान् करिष्यामि तथा स्वदेशस्य भारतस्य रक्षणं करिष्यामि च। जय हिंद, जय भारत अस्तु।